नमस्ते। अद्यतनपञ्चाङ्गम् विश्वावसु संवत्सरः दक्षिणायनं शरत् ऋतुः तुलामासः कृष्णपक्षः अमावास्या तिथिः हस्तनक्षत्रम् इन्दुवासरः। सूक्तिः सुखार्थिनः कुतो विद्या विद्यार्थिनः कुतः सुखम्। Where is knowledge for those who desire comfort, and where is luxury for those who seek knowledge? अद्यतन कथा। मायिकः आम्रवृक्षः। एकस्मिन् ग्रामे कुत्रचित् उद्याने केशवः नाम बालः अटति स्म। सः अकस्मात् भोलू नामकं पुरुषम् अमिलत्। भोलुः ऐन्द्रजालिकः आसीत्। सः प्रतिदिनम् उद्यानम् आगत्य एकस्य आम्रवृक्षस्य अधः उपविश्य मन्त्रपठनं करोति स्म। मन्त्रपठनात् अनन्तरम् आम्रवृक्षे बहूनि आम्रफलानि फलन्ति स्म। तानि आम्रफलानि झटिति पक्वानि भूत्वा भूमौ पतन्ति स्म। तेषु रुचिकराणि फलानि कानिचित् भोलुः खादति स्म। अविष्टानि फलानि ग्रामे स्थितेभ्यः दीनजनेभ्यः वितरति स्म। केशवः आश्चर्यचकितः सञ्जातः। भोलोः पादयोः पतित्वा विज्ञापनम् अकरोत्। भोः, मह्यमपि तत् मन्त्रं पाठय। भोलुः केशवाय मन्त्रं शिक्षयितुं सज्जः आसीत्। हे केशव, अस्य मन्त्रस्य प्रयोगः कदापि स्वार्था न करणीयः। अयं मन्त्रः तावत् पर्यन्तं शक्तिमान् भवति यावत् त्वम् असत्यं न वदसि। एवं भोलुः केशवं मन्त्रम् अपाठयत्। केशवः स्वग्रामस्य उद्यानं गत्वा एकस्य आम्रवृक्षस्य अधः स्थित्वा मन्त्रस्य उच्चारणं करोति स्म। सः बहूनि आम्रफलानि प्राप्तवान्। सः आम्रफलानि आपणे विक्रीणाति। कतिचित् दिनेषु महान् धनिकः सञ्जातः। तस्य राज्यस्य राजा केशवस्य मायिका आम्रफलानां विषये श्रुतवान्। सः केशवम् आहूय पृच्छति स्म, हे केशव, त्वम् इदम् इन्द्रजालं कुत्र शिक्षितवान्? इदं श्रुत्वा केशवः अतीव सन्तुष्टः अभवत्। परन्तु सः भोलोः विषयं वक्तुं न इच्छति स्म। सः राजानम् अकथयत्, हे राजन्, अहम् अतिदूरे पाठशालायां बहुभिः ज्ञानिभिः सह उषित्वा इदं मन्त्रम् अशिक्ष्ये। राजा अवदत्, अस्तु, अधुना अस्माकं पुरतः अस्य मन्त्रस्य प्रयोजनं दर्शय। तं द्रष्टुं राज्ञा सह महाराणी मन्त्रिणः च उद्यानम् अगच्छन्। केशवः एकस्य विशालः आम्रवृक्षस्य अधः स्थित्वा मन्त्रपठनं प्रारब्धवान्। परन्तु किमपि न अभवत्, यतः सः राज्ञः सकाशम् असत्यम् अकथयत्। सः अतीव लज्जितः भूत्वा राजानं सर्वं सत्यम् अकथयत्। ततः राजा उक्तवान्, केशव, त्वं स्वगुरोः द्रोहं कृतवान्। गच्छ, स्वगुरो क्षमापणं याचय। यदि सः त्वां क्षमापयति तर्हि पुनः मन्त्रशक्तिं प्राप्स्यसि। केशवः भोलोः क्षमापणं प्रार्थयति स्म, परन्तु सः मन्त्रसिद्धिं पुनः न प्राप्तवान्। अस्याः कथायाः नीतिः असत्यं न वक्तव्यं, सर्वदा धर्माचरणं श्रेष्ठः मार्गः। कथा अवगता वा? प्रश्नाः।
भोलुः कः आसीत्? भोलुः कः आसीत्? भोलुः प्रतिदिनम् उद्यानम् आगत्य किं करोति स्म? भोलुः प्रतिदिनम् उद्यानम् आगत्य किं करोति स्म? किमर्थं बहूनि आम्रफलानि फलन्ति? किमर्थं बहूनि आम्रफलानि फलन्ति स्म? केशवः भोलोः पादयोः पतित्वा किम् उक्तवान्? केशवः भोलोः पादयोः पतित्वा किम् उक्तवान्? भोलुः केशवाय मन्त्रं शिक्षयितुं पूर्वं किम् अवदत्? भोलुः केशवाय मन्त्रं शिक्षयितुं पूर्वं किम् अवदत्? केशवः कथं महान् धनिकः सञ्जातः? केशवः कथं महान् धनिकः सञ्जातः? केशवः राजानं किम् असत्यम् अवदत्? केशवः राजानं किम् असत्यम् अवदत्? किमर्थं केशवः विशाल आम्रवृक्षस्य अधः स्थित्वा मन्त्रपठनं कर्तुमपि किमपि न प्राप्तवान्? केशवः किमर्थम् आम्रवृक्षस्य अधः स्थित्वा मन्त्रपठनं कृत्वापि किमपि न प्राप्तवान्? अन्ते राजा किम् अवदत्? अन्ते राजा किम् अवदत्? कथायाः नीतिः का? कथायाः नीतिः का? धन्यवादः।